Enggak, halo. Om Trayambakam Yajamahe Sugandhim Pushtivardhanam Purvarukamiva Bandhanan Mrutyur Mokshiya Mamrutat Om Trayambakam Yajamahe Sugandhim Pushtivardhanam ओम त्र्यंबकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् वर्धनात् मृत्युर्मुक्षीमामृतात् स्वाहा ओम त्र्यंबकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीमामृतात् स्वाहा ओम त्र्यंबकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् वर्धनात् मृत्युर्मुक्षीमामृतात् स्वाहा ओम त्र्यंबकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् वर्धनात् मृत्युर्मुक्षीमामृतात् स्वाहा ओम त्र्यंबकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीमामृतात् स्वाहा ओम त्र्यंबकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीमामृतात् स्वाहा ओम त्र्यंबकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीमामृतात् स्वाहा ओम त्र्यंबकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीमामृतात् स्वाहा ओम त्र्यंबकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीमामृतात् स्वाहा ओम त्र्यंबकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीमामृतात् स्वाहा ओम त्र्यंबकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीमामृतात् स्वाहा ओम त्र्यंबकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीमामृतात् स्वाहा ओम त्र्यंबकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीमामृतात् स्वाहा नमसे स्वाहा ओम रिम चंद्रमसे स्वाहा ओम रिम चंद्रमसे स्वाहा ओम रिम भौमाय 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 स्वाहा ओम रिम बुधाय स्वाहा ओम रिम बुधाय स्वाहा ओम रिम बुधाय स्वाहा ओम रिम बुधाय स्वाहा ओम रिम बृहस्पतये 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 स्वाहा ब्रिम शुक्राय स्वाहा ब्रिम शुक्राय स्वाहा ब्रिम शुक्राय स्वाहा ब्रिम शुक्राय स्वाहा ब्रिम शनेश्वराय स्वाहा ब्रिम शनेश्वराय स्वाहा ब्रिम शनेश्वराय स्वाहा ब्रिम शनेश्वराय स्वाहा ब्रिम राहवे स्वाहा ब्रिम राहवे स्वाहा ब्रिम राहवे स्वाहा ब्रिम राहवे जय महादेव। મારા તમામ વાળા ભાવિ ભક્તોને જણાવું કે આજે આ દેશ સાથે આખું વિશ્વ જ્યારે કોરોના મહામારીથી સંકળાયું છે ત્યારે ભૂદેવવતી આ દેશ માટે આ વિશ્વ કલ્યાણ માટે મેં આજે મહાદેવની પૂજા કરી અને મારા ઘરે રાજ્ય સરકારના આદેશ મુજબ બહાર ન નીકળીને ઘરમાં ને ઘરે રહી આ યજ્ઞ મેં કર્યો છે કે વિશ્વનું કલ્યાણ થાય અને આજે વિશ્વની અંદર જે કોરોનાગ્રસ્ત સંક્રમિત થયેલા જે વ્યક્તિઓ છે જલ્દીથી સાજા થાય અને આ રોગમાંથી દરેકને મુક્તિ મળે એ માટે મેં આજે મારા ઘરે મેં મહાદેવનું યજ્ઞ કરી પૂજા કરી અને મહાદેવને પ્રાર્થના કરી ભૂદેવવતી કે હે મહાદેવ આ રોગોમાંથી મુક્તિ આપો અને સર્વ વિશ્વનું કલ્યાણ કરો એવા ભાવાર્થે આજે મેં વિશ્વ યજ્ઞ કર્યું છે વિશ્વ કલ્યાણ અર્થે યજ્ઞ કરીશ્યામી।